ಶ್ರೀ ಗುರುಭ್ಯೋ ನಮಃ. ಹರಿ ಓಂ. ಶ್ರೀ ಗಣೇಶಾಯ ನಮಃ. ಶ್ರೀಮಾತ್ರೇ ನಮಃ. ಓಂ ಈಶ ತಾಂಡವ ಸಾಕ್ಷಿಣ್ಯೈ ನಮಃ. ஸ்ரீமத்தேவி பாகவத மகாபுராண மூல பாராயணம் ஸ்கந்தம் 6 அத்தியாயம் 3 விருத்ரன் வீரம். ஓம் நமச்சண்டிகாயை வியாசோவாச்ச கிருத்தஸ்வத்யயனோ விருத்ரோ ब्रह्मणैर्वेदपारगहि निर्जगामरतारूढो हन्तुं शक्रं महाबलः तदैव राक्षसा क्रूराः पुरा देवपराजिताः समाजग्मुच्यसैवार्थं वृत्रं ज्ञात्वा महाबलम् इन्द्रदूतास्तु तं दृष्ट्वा युद्धाय तु समागतं वेगातागत्य वृत्तान्तं शशंसुस्तस्य चेष्टितं दूता ऊचुः स्वामी शीघ्रमिहायाति वृत्रो नाम रिपुस्तव बलवान् स्यन्दने रूढः त्वष्ट्राचोत्पातितः किल. अभिचारेण नाशार्थं तव क्रोधान्वितेन वै पुत्रघाताभितप्तेन सहो राक्षसैर्युतः यत्र कुर्महाभाग शीघ्रमायाति साम्प्रतं मेरुमन्दरसङ्काशो घोरशब्दो अतिदारुणः एतस्मिन्नन्तरे तत्र भीता देवगणाभृशम् आगत्योचुसुरपतिं शृण्वन्तं दूतभाषितं गणावोचुः मघवन् दुर्निमित्तानि भवन्ति त्रिदशालये बहूनि भयशंसीनि पक्षिणां विरुतानि च काकगृध्रास्तथा कंकाध्यादारुणाः खगाः रुदन्ति विकृतैः शब्दैः रुत्कारैः श्रूयते अतिमहाशब्दो रुदतीनां निशासु च राक्षसीनां महाभाग भवनोपरि दारुणः प्रपतन्ति ध्वजास्तूर्णं विना वातेन मानद प्रभवन्ति महोत्पाता दिवि भूम्यन्तरिक्षयाः कृष्णाम्बरधरा नार्यो भ्रमन्ति च गृहे गृहे यान्तु यान्तु गृहात्तूर्णं कुर्वन्त्यो विकृतानना रात्रौ स्वप्नेषु कान्तानां सुप्तानां निजमन्दिरे केषां लुनन्ति राक्षस्यो भीषयन्त्यो वृषातुराः एवं विधानि देवेश भूकम्पोल्कादयस्तथा गोपा व्यासोवाच इति तेषां वच श्रुत्वा चिन्तामाप सुरेश्वरः बृहस्पतिं समाहूय पप्रच्छ च मनोगतम् इन्द्रोवाच ब्रह्मन् किमुत घोराणि निमित्तानि भवन्ति वेवाता च दारुणावान्ति प्रपतन्त्यलका गतः सर्वज्ञोऽसि महाभाग समर्थो विघ्ननाशने बुद्धिमां शास्त्रतत्त्वज्ञो देवदातानां गुरुस्तथा गुरुशान्तिं विधानज्ञ शत्रुक्षयविदायिनीं यथा मे न भवेत् दुःखं तथा कार्यं विधीयतां. बृहस्पतिर्वाच किं करोमि सहस्राक्ष त्वयाद्य दुष्कृतं कृतम् अनागसं मुनिं हत्वा किं फलं समुपार्जितम् अद्युग्रं पुण्यपापानां फलं भवति सत्वर परोपतापनं कर्म न कर्तव्यं कदाचन न सुखं विन्दते प्राणी परपीठपरायणः मोहलोभात् ब्रह्महत्या कृता शक्रत्वयाधुना तस्य पापस्य सहसा फलमेतदुपागतम् अवद्य सर्वदेवानां जातोऽसौ वृत्रसंज्ञकः हन्तुं त्वां स समायाति दानवै बहुभिर्वृतः आयुधानि च सर्वाणि वज्रतुल्यानि वासव त्वष्ट्रा दत्तानि दिव्यानि गृहीत्वा समुपस्थितः समागच्छति दुर्दर्शो रथारूढप्रतापवान् देवेन्द्रप्रलयं कुर्वन् हास्यं मृत्युर्भविष्यति कोलाहलस्तथा जातः तथा ब्रुवति वाक्पदौ गन्धर्वा किन्नरा यक्ष
सदनानि विहायैवाम् अरा सर्वा पलायिताः तद्दृष्ट्वा महताश्चर्यं शक्रश्चिन्तापरायणः आज्ञापयामास तदा सेनोद्योगाय सेवकान् आनयद्वं वसून् रुद्रान् अश्विनौ च दिवाकरान् भूषणं च भगं वायुं कुबेरं वरुणं यमं विमानेषु समारुह्य सायुधासुरसत्तमाः समागच्छन्तु तरसा शत्रुरायाति साम्प्रतम् इत्याज्ञाप्य सुरपतिः समारुह्य गजोत्तमं बृहस्पतिं पुरोधाय निर्गजो निजमन्दिरात् तथैव त्रिदशा सर्वे स्वं स्वं वाहनमास्थिताः युद्धाय कृतसङ्कल्पा निर्ययुशत्रपाणयः वृद्रोत दानवैर्युक्तः सम्प्राप्तो पर्वतं देवतावासं रम्यं पादपशोभितम् इन्द्रोऽप्यागत्य सङ्ग्रामं चकार मानसोत्तरे पर्वते देवतायुक्तो वाचस्पतिपुरःसरः तत्राबुद्धारणं युद्धं वृत्रवासवयोस्तदा गदासि परिगैपाशैः बाणैः शक्तिपरश्वतैः मानुषेण प्रमाणेन सङ्ग्रामशरतां शतं बभूव पयतो नृणां मृषीणां भावितात्मनां वरुण प्रथमं भग्नः ततो वायुगण किल यमो विभावसुश्चक्र सर्वे ते निर्गतारणात् पलायन परान् दृष्ट्वा देवानिन्द्रपुरोगमान् वृत्रोऽपि पितरं प्रागादाश्रमस्थं मुदान्वितं प्रणम्य प्राह त्वष्ट देवा विनिर्जिता सर्वे सेन्द्रा समरसंस्थिताः वितृतास्ते गतास्थानं यथा सिंहान् मृगा गजाः इन्द्रपदादिरगमन्मया नीतो गजोत्तमः ऐरावतोऽयं भगवान् न गृहाणद्विरतोत्तमं न हतास्ते मया यस्माद्युक्तं पीतमारणम् आज्ञापय पुनस्तात् किं करोमि तवेप्सितं निर्जरा निर्गता सर्वे भयभीता स्मरातुराः इन्द्रोऽप्यैरावतं त्यक्त्वा भयभीतपलायतः व्यासोवाच इति पुत्रवच श्रुत्वा त्वष्टा प्राह मुदान्वितः पुत्रवान् अद्य जातोऽस्मि सफलं मम जीवितं त्वयाहं पावितः पुत्र गतो मे मानसोज्ज्वरः शृणु वक्ष्याम्यहं पुत्रहितं तेद्य निशामय तपः कुरु महाभाग सावधानस्थिरासनः विश्वासो नैव कर्तव्यः केषाञ्चित् भागशासनः शत्रुस्ते शलकर्तास्ति नानाभेदविशारदः तपसा प्राप्यते लक्ष्मीः तपसा राज्यमुत्तमं तपसा फलबुद्धिः स्यात् सङ्ग्रामे विजयस्तथा आराध्य द्रहिणं देवं लब्ध्वा वरमनुत्तमं जहिशक्रं दुराचारं ब्रह्महत्या समावृतं सावधानस्थिरो भूत्वा दातारं भज शङ्करं वाञ्छितं स वरं दद्यात् सन्तुष्टश्चतुराननः दोषयित्वा विश्वयोनिं ब्रह्माणममितौजसम् अविनाशी त्वमासाद्य वैरं मनसि मे पुत्र वर्तते सुदकादचं न शान्तिमनुगच्छामि न स्वभामि सुखेन तापसो मे हतः पुत्रो विरागापाप्मना यतः न विन्दामि सुखं वृत्रत्वं मामुत्तरदुःखितं व्यासोवाच तदा कर्ण्यपितुर्वाक्यं वृत्रक्रोधयुतस्तदा आज्ञामादाय च पितुः जगाम तपसे मुदा गन्धमादनमासाद्य पुण्यां देवदुनीं शुभां स्नात्वा कुशासनं कृत्वा संस्थितश्च स्थिरासनः त्यक्त्वान्नं वारिपानं च योगाभ्यासपरायणः ध्यायन् विश्वं सृजं चित्ते शोपविट्टस्थिरासने भगवतं तपस्यन्तं ज्ञात्वा चिन्तातुरो ह्यभूत् गन्धर्वान् प्रेषयामास यक्षांश पन्नगान् सर्पान् किन्नरानामितौ जसः विद्याधरान् अप्सरसो देवदूताननेकशः उपायास्तैः कृता सम्यक् तापो विघ्नाय मायिभिः न चचाल ततो ध्यानात् त्वाष्ट्रपरमतापसः इति श्रीमद्देवी भागवत महापुराणे अष्टादशसाहस्र्यां संहितायां षष्ठस्कन्धे ब्रह्मण समाराधनाय त्वष्ट्रा वृत्रोपदेशवर्णनं नाम तृतीयोऽध्यायः। ओं श्री जगदम्बार्पणमस्तु।